हरिः ओं सर्वेभ्यो नमस्कारः। वयं जानीमः कृष्णमन्दिरं जगति सर्वत्र सन्ति, किन्तु यूरोप् खण्डे केचन स्थानानि सन्ति। तत्र जनाः गोसेवा कुर्वन्ति, महिलाः सज्जनं च भारतीयवस्त्राणि धारयन्ति, सात्विकभोजनं खादन्ति। तेषां बालकः गुरुकुलं पठन्ति, कृष्णकीर्तनं कुर्वतः सुखेन वसन्ति। एतादृश स्थानं विषये अहम् आगामी वर्षे चर्चां कर्तुम् इच्छामि। अद्भुतः वर्षः दत्तवान् श्रीकृष्णाय धन्यवादः। पुनर्मिलामः। जय श्रीराम।